वेङ्कटेशाय नमः। अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य उदकौशिकऋषिः श्रीसीतारामचन्द्रो देवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमद्हनुमान् कीलकम् श्री सीतारामचन्द्र प्रीत्यर्थे जपे विनियोगः अतध्यानं ध्यायेदाजानुबाहुं तदपद्मासनस्थं पीतं वासोपसानं नवकललसस्पर्धिनेत्रं प्रसन्नं वामाङ्कारूढसीता मुखकमलनिललोचनं नीरदाभं नानालङ्कारदीप्तं तदलमुरुजटामण्डलं रामचन्द्रं ध्यानं चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं नीलोत्पलश्यामं रामं राजीवलोचनं जानकी लक्ष्मणोपेतं जटामुकुटमण्डितं सासितूर्णधनुर्बाणं चरान्तकं स्वलीलया जगद्रातुं आविर्भूतमजं विभुं रामरक्षापते प्राज्ञः आपद्दीं सर्वकामदां शिरो मे राघवः पातु बालं दशरथात्मजः कौसल्ये रोदृशो पातु विश्वामित्रप्रियश्रुति घ्राणं पातु मुखत्राता मुखं सौमित्रिवत्सलः जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः करौ सीतापतिः पातु हृदयं जामदग्नजित् मध्यं पातु करध्वंसी नाभिं जाम्बवदाश्रयः सुग्रीवे शङ्खकी पातु सप्तिनी हनुमत्प्रभुः ऊरू रघुतमः पातु रक्षकुलविनाशकृत् जानुनी शेतकृत् पातु जङ्गे दशमुखान्तकः पादौ विभीषणः शीलः पातु रामोऽखिलं वपुः एतां रामबलोपेतां रक्षाम्यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विजयी भवेत् पातालभूतलव्योमचारिणश्चर्मचारिणः न तुष्णो विशक्तास्ते रामनामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्मुक्तिं मुक्तिं च विन्दति जगज्जयत्रेकमन्त्रेण रामनाम्नाभिरक्षितं यः कण्ठे धारयेत् तस्य करस्तात् सर्वसिद्धयः वज्रपञ्जरनादेदं यो रामकवचं स्मरेत् अव्याहतां सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः
क्षणाय मम राम लक्ष्मणा भक्ततः परिसरैव गच्छताम् सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् ममाग्रतो नित्यम् रामः पातु स लक्ष्मणः रामोदाशरथी शूरो लक्ष्मणानुचरो बली काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो लग्नेशः पुराणपुरुषोत्तमः जानकी वल्लभः श्रीमान् अप्रमेय पराक्रमः इत्येतानि जपे नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधायुतं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं सुवन्दिनामभिर्दिव्यैः ते संसारिणो नरः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्तं दशरथतनयं श्यामलं शान्तिमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणार्यं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायां पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम प्रणताकश राम राम श्रीराम राम शरणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ वचसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरन्तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् तर्जनं भवबीजानां तर्जनं सुखसम्पदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता विशाचरचमू रामाय तस्मै नमः रामानास्ति परायणं वरधरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर सहस्रनाम तत्तुल्यं राम नाम वरानने इति श्रीमुखकौशिकविरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम् श्रीरामचन्द्रार्पणम्।
अधुना भवन्तः